श्रीमद्रामायणे बालकाण्डे पञ्चत्रिंशः सर्गः। उपास्य रात्रिशेषं तु शोणाकूले महर्षिभिः निशायां सुप्रभातायां विश्वामित्रोऽभ्यभाषत। सुप्रभाता निशाराम पूर्वा सन्ध्या प्रवर्तते, उत्तिष्ठोत्तिष्ठ भद्रन्ते गमनायाभिरोचया। तच्छ्रुत्वा वचनं तस्य कृत्वा पौर्वाह्निकीं क्रियां गमनं रोचयामास वाक्यं चेदमुवाचः। अयं शोणः शुभजलः गाधः पुलिनमण्डितः, कतरेण पथा ब्रह्मन् सन्तरिष्यामहे वयम्। एवमुक्तस्तु रामेण विश्वामित्रो ब्रवीदिदम्, एष पन्था मयोद्दिष्टः येन यान्ति महर्षयः। एवमुक्ता महर्षयो विश्वामित्रेण धीमता, पश्यन्तस्ते प्रयाता वै वनानि विविधानि च। ते गत्वा दूरमध्वानम् गतेऽर्धदिवसे तदा जाह्नवीं सरितां श्रेष्ठां ददृशुः मुनिसेवितां। तां दृष्ट्वा पुण्यसलिलां हंससारससेवितां बभूवुर्मुदिताः सर्वे मुनयः सह राघवाः। तस्यास्तीरे ततश्चक्रुः त आवासपरिग्रहं, ततः स्नात्वा यथा न्यायं सन्तर्प्य पितृदेवताः, हुत्वा चैवाग्निहोत्राणि प्रास्य चामृतवद्धविः। विविशुः जाह्नवीतीरे शुचौ मुदितमानसाः, विश्वामित्रं महात्मानं परिवार्य समन्ततः। अध तत्र तदा रामः विश्वामित्रमथाब्रवीत्, भगवन् श्रोतुमिच्छामि गङ्गां त्रिपथगां नदीम्। त्रैलोक्यं कथमाक्रम्य गता नदनदीपतिं, चोदितो रामवाक्येन विश्वामित्रो महामुनिः, वृद्धिं जन्म च गङ्गायाः वक्तुमेवोपचक्रमे। शैलेन्द्रो हिमवान्नाम धातूनामाकरो महान्, तस्य कन्याद्वयं राम रूपेणाप्रतिमं भुवि। या मेरुदुहिता रामा तयोर्माता सुमध्यमा, नाम्ना मनोरमा नाम पत्नी हिमवतः प्रिया। तस्यां गङ्गेयमभवत् ज्येष्ठा हिमवतः सुता, उमा नाम द्वितीया भूत्, नाम्ना तस्यैव राघव। अथ ज्येष्ठां सुराः सर्वे देवतार्थचिकीर्षया, शैलेन्द्रं वरयामासुः गङ्गां त्रिपथगां नदीम्। ददौ धर्मेण हिमवान् तनयां लोकपावनीं, स्वच्छन्दपथगां गङ्गां
त्रैलोक्यहितकाम्यया प्रतिगृह्य ततो देवाः त्रिलोकहितकारिणः गङ्गामादायते गच्छन् कृतार्थेनान्तरात्मना याचान्या शैलदुहिता कन्यासीद्रघुनन्दना उग्रं सा व्रतमास्थाय तपस्ते पे तपोधना उग्रेण तपसा युक्तां ददौ शैलवरसुतां रुद्राया प्रतिरूपाय उमां लोकनमस्कृताम् एते ते शैलराजस्य सुते लोकनमस्कृते गङ्गा च सरितां श्रेष्ठा उमा देवी च राघव एतत्ते सर्वमाख्यातं यथा त्रिपथगा नदी खं गता प्रथमं तात गतिं गतिमतां वर सैषा सुरनदी रम्या शैलेन्द्रस्य सुता तदा सुरलोकं समारूढा विपापा जलवाहिनी इति श्रीमद्रामायणे बालकाण्डे पञ्चत्रिंशः सर्गः सम्पूर्णः।